नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे सर्वेषां श्रोतॄणां स्वागतम् अस्ति। विगते पाठे कई गई शब्दे इत्येतावत् पर्यन्तं केषाञ्चित् धातूनां रूपाणि उक्तानि, ततः अग्रे शै श्रै पाके इत्यारभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। तत्र शै इति धातोः रूपाणि लटि शायति शायतः शायन्ति, लिटि शशौ शशतुः शशुः, शशिथ शशाथ, शशथुः शशः, शशौ शशिव शशिम, लुटि शाता, लृटि शास्यति, लोटि शायतु, लङि अशायत, विधिलिङि शायेत, आशीर्लिङि शायात। एत्वं नास्ति, इर्लिङि इत्यनेनापि नास्ति। घुमास्था इत्यादौ अन्तर्भावाभावात्। किञ्च वान्यस्य संयोगादेः इत्यनेनापि नास्ति, संयोगादित्वाभावात्। लुङि अशासीत्, लृङि अशास्यत्। विभाषा घ्राधेट् शाच्छासः इत्यत्र यद्यपि शा इत्यस्य ग्रहणं वर्तते, परन्तु तत्र व्याख्यानात् शा इत्यनेन दैवादिकः यः शो तनुकरणे इति धातुः वर्तते, श्यन् विकरणः, तस्यैव ग्रहणं भवति। अतः अस्य ग्रहणं नास्ति। अस्य ग्रहणाभावात् शिचो लुक् न भवति। विभाषा घ्राधेट् शाच्छासः इत्यनेन किं क्रियते? विकल्पेन शिचो लुग् विधीयते। स अस्य धातोः अस्मात् धातोः परस्य शिचः लुकं न विदधाति। किमर्थं? तत्र शा इत्यनेन दैवादिकस्य शन् विकरणस्यैव ग्रहणात्। अतः लुङि अशासीत् इत्येव रूपं, लृङि अशास्यत्। श्रै धातोः रूपाणि लटि श्रायति, लिटि शश्रौ शश्रतुः शश्रुः, लुटि श्राता, दृटि श्रास्यति, लोटि श्रायतु, लङि अश्रायत, विधिलिङि श्रायेत, आशीर्लिङि अस्य संयोगादित्वात् हेतु विकल्पेन रूपद्वयं भवति, श्रेयात् श्रायात्। लुङि अश्रासीत्, लृङि अश्रास्यत्। अग्रे वर्तते पै ओ वै शोषणे। शोषणे अर्थे एतौ द्वौ धातु। पै इत्यस्य रूपाणि लटि पायति, लिटि पपौ पपतुः पपुः, लुटि पाता, दृटि पास्यति, लोटि पायतु, लङि अपायत, विधिलिङि पायेत, आशीर्लिङि पायात्। अस्यापि इर्लिङि इति एत्वं न भवति। यद्यपि घूमस्था गा पा जहातिषां हलि इत्यत्र पा इत्यस्य ग्रहणम् अस्ति, तथापि अस्य ग्रहणं न भवति तत्र। किमर्थं न भवति इति ग्रन्थकारः स्वयमेव अग्रे वदति। अतः पङ्क्तिपाठानन्तरं वदिष्यामः। लुङि अपासीत्, घातिस्था घुपा भूभ्य इत्यनेनापि न भवति। अस्मात् पा धातोः परस्य सिचो लुक्, अतः अपासीत् इत्येव। लृङि अपास्यत्। ओ वै शोषणे वर्तते, ओकारः इत् वर्तते, धातुः अस्ति वै। वै धातोः रूपाणि लटि वायति, लिटि ववौ ववतुः ववुः, लुटि वाता, लृटि वास्यति, लोटि वायतु, लङि अवायत, विधिलिङि वायेत,
आशीर्लिंगी वायात, लुंगी अवासीत, लृंगी अवास्यात, पायात अपासीत। पै धातो आशीर्लिंगी पायात इति रूपम लिखितम, लुंगी अपासीत इति रूपम लिखितम। किमर्थम लिखितम? यतो हि तत्र आशंका जायेत यद पायात इत्यत्र एर्लिंगी इत्यनेन एत्वं कथं न भवति। एर्लिंगी इति सूत्रे घूमा स्था गा पा जहातिशाम इति पदस्य अनुवृत्तिरस्ति। तत्र पा वर्तते, अयमपि पा अस्ति, अतः अस्य एत्वेन भाव्यम्। अपासीत इत्यत्र गातिस्था घूपा भूभ्यः सिचः परस्मैपदेषु इत्यत्र पा इति ग्रहणम् अस्ति। अतः अस्मात् पा धातोः परस्य सिचो लुका भाव्यं कथं न भवति इति आशंका समाधानार्थम् एतद् रूपद्वयं लिखितम्। आशंका समाधीयते पंक्त्या। पंक्तिरस्ति घूमास्थेति ईत्वं, तदपवादः एर्लिंगी इति एत्वं, गातिस्था इति सिज्लुक् च न पारूपस्य लाक्षणिकत्वात्। अयं पा धातुः लाक्षणिकः वर्तते, उपदेशे पै इति वर्तते, तस्य ऐकारस्य आदे च उपदेशे षिति इति आत्वे कृते पा इति रूपं भवति। किंच पा पाने इति धातुः प्रतिपदोक्तः वर्तते, तत्र प्रतिपदोक्तस्य ग्रहणं भवति, न तु लाक्षणिकस्य। लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया। अस्याः परिभाषायाः बाधिका परिभाषा वर्तते गामादा ग्रहणेष्वविशेषः। यत्र गा ग्रहणं, यत्र मा ग्रहणं, यत्र दा ग्रहणं, दा ग्रहणेन धारूपस्यापि ग्रहणं भवति। तत्र इयं परिभाषा न प्रवर्तते, तत्र तु लाक्षणिकस्यापि ग्रहणं भवति, प्रतिपदोक्तस्यापि तु भवत्येव। यथा दाधा घ्वदापि इत्यत्र उक्तं, तत्र दारूपस्य प्रतिपदोक्तस्यापि लाक्षणिकस्यापि ग्रहणम् अस्ति, तथैव दारूपस्यापि। अत्र पा ग्रहणे गामा दा ग्रहणेष्वविशेषः इति परिभाषा तु न प्रवर्तते, अतः लक्षण प्रतिपदोक्त परिभाषया लाक्षणिकत्वात् अस्य धातोः ग्रहणं नास्ति। घूमास्था गापा जहातिशाम इत्यत्र नास्ति, अतः एतेन सूत्रेण ईत्वम् अपि न भवति। तदपवादः ईत्वापवादः एर्लिंगी इत्यनेन आशीर्लिंगी एत्वम् अपि न भवति। किंच गातिस्था इति सिज्लुक् अपि न भवति, पारूपस्य लाक्षणिकत्वात्। अग्रे धातुरस्ति ष्टै वेष्टने, लपेटना हिंदी भाषायां भवति वेष्टनम्। शोपदेशः धातुः वर्तते, धात्वादेशः सः मूर्धन्यस्य दन्त्यादेशो भवति। मूर्धन्य शकारापाये ष्टुत्व निवृत्तिर्भवति, रूपं भवति स्तै। स्तै धातोः रूपं लटि स्तायति, लिटि तस्तौ तस्ततुः तस्तुः, लुटि स्ताता, लिटि स्तास्यति, लोटि स्तायतु, लङि अस्तायत, विधिलिंगी स्तायेत, आशीर्लिंगी संयोगादित्वात् वान्यस्य संयोगादेः इति एत्व विकल्पेन स्तेयात् स्तायात् इति रूपद्वयम्। लुङि अस्तासीत्, दृङि अस्तास्यत्। शणै वेष्टने, अयमपि वेष्टने अर्थे वर्तते, अयमपि शोपदेशः अस्ति। मूर्धन्य शकारस्य धात्वादेशः शः सः इति दन्त्यादेशे ष्टुत्व निवृत्तौ स्नै इति धातुरूपं भवति। तस्य रूपाणि लटि स्नायति,
लिटि सस्नौ सस्नतु सस्नुः, लुटि स्नाता लृटि स्नास्यति, लोटि स्नायतु, लङि अस्नायत, विधिलिंगि स्नायेत, आशीर्लिंगि स्नेयात स्नायात, लुङि अस्नासीत, लिंगि अस्नास्यत। शोभायां च इत्येके केचन शोभायां अर्थेपि अयं धातुरस्ति इति वदन्ति। शौचे इत्यन्ये अन्ये शौचे अर्थे अपि वदन्ति। स्नायति। अग्रे दैप शोधने, शोधने अर्थे संशोधने अर्थे दैप धातुः वर्तते। दाधाघ्वदाप इत्यत्र दाप इत्यनेन दैपः अपि ग्रहणम् अस्ति। दैपः आदे च उपदेशेषिति इति आत्वे कृते दाप रूपं भवति। पकार सत्वेपि एत्वं प्रवर्तते। नानुबन्धकृत मनेजन्तत्वम् इति परिभाषा बलेन। अतः अस्य घुसंज्ञायाः निषेधो वर्तते। अदाप अर्थात दाप दैपौ विना। दारूपस्य घुसंज्ञा अस्ति किन्तु दापः दाप लवने इत्यस्य दैपः दैप शोधने अस्य धातोः ग्रहणं न भवति। अस्य घुसंज्ञा नास्ति। अतः घुसंज्ञा प्रयुक्तं कार्यम् अस्य न भविष्यति। एर्लिङि इत्यनेन एत्वं न भविष्यति। आशीर्लिङि लुङि गातिस्था घूपा भूभ्य परस्मैपदेषु इत्यनेन सिज लुक् न भविष्यति। अतः रूपाणि लटि दायति, लिटि ददौ ददतुः ददुः, लुटि दाता, लिटि दास्यति, लोटि दायतु, लङि अदायत, विधिलिङि दायेत, आशीर्लिङि दायात, लुङि अदासीत, लृङि अदास्यत। दायात इत्यत्र एत्वं, अदासीत इत्यत्र सिज्लुक् च न भवतः इति बोधयितुम् एते रूपे लिखिते। तत्र हेतुरपि लिखितः अघुत्वात् एत्व सिज्लुकौ न। अस्य धातोः घुसंज्ञा नास्ति। अदाप इति निषेधात्। अतः घुत्वा भावे एर्लिङि इति एत्वमपि न भवति। गातिस्था घूपा भूभ्य सिच परस्मैपदेषु इति सिज लुक् अपि न भवति। अतः अदासीत इत्येव रूपम्। अग्रे अस्ति पा पाने। पाने अर्थे पा धातुः वर्तते। अस्यैव पा धातोः स्थाने पिबादेशो भवति। सूत्रं स्मर्यते। पा ग्रा ध्मा स्था मना दाण दृश्यर्ति सर्ति षद सदाम्। एकं पदम्। पिब जिघ्र धाम तिष्ठ मन यच्छ पश्यर्छ धौ शीय सीधा इति प्रथमा बहुवचनार्थं द्वितीयं पदं। क्रमेण आदेशाः भवन्ति। प्रथमः एव धातुः वर्तते पा, तस्य स्थाने आदेशो भवति पिबः। अकारान्तः आदेशः अस्ति। आदेशस्य अकारान्ततया इकारस्य उपधायाम् अभावात् गुणो न भवति। यदि आदेशः बकारान्तः स्यात् तर्हि उपधायाम् इकारो भवेत्। तर्हि तस्य पुगन्तलघुपथस्य च इति गुणापत्तिः स्यात्। अतः गुणापत्तिनिवारणाय अकारान्तः उपदेशः कृतः। पाधातोर्लटि तिपि शपि, शपि परतः पाघ्राध्मा इति सूत्रेण पा इत्यस्य स्थाने पिबादेशो भवति। पिबादेशे कृते पिब अति इति रूपं जायते। अतो गुणे इति पररूपे
पिबति इति रूपम्। अतः लटि रूपाणि भवन्ति पिबति पिबतः पिबन्ति पिबसि पिबथः पिबथः पिबामि पिबावः पिबामः। पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः धाराधरो वर्षति नात्महेतोः परोपकाराय सतां विभूतयः। पिबन्ति इति प्रयोगः वर्तते। नद्यः स्वस्य जलस्य पानार्थं स्वयमेव प्रयोगं न कुर्वन्ति। नद्याः जलानि अन्ये जीवजन्तवः सर्वेपि पिबन्ति। मनुष्याः अपि पिबन्ति, पक्षिणः अपि पिबन्ति, पशवः अपि पिबन्ति। वेणुगीते अस्य प्रयोगः आयाति गावश्च कृष्णमुकुटिर्गत वेणुगीत पीयूषमुत्तमितकर्णपुटैः पिबन्त्यः। तत्र लटः स्थाने शत्रादेशो वर्तते। शत्रादेशे कृते पिबत् इति रूपं भवति। शपि परे पिबादेशे तस्य स्त्रीलिङ्गे पिबन्ति इति रूपं भवति। तस्य बहुवचने पिबन्त्यः इति प्रयोगः। लिटि पाधातोः रूपाणि पपौ पपतुः पपुः पपिथ पपाथ पपथुः पप पपौ पपिव पपिम। लुटि पाता दृटि पास्यति लोटि पिबतु लङि अपिबत विधिलिङि पिबेत। आशीर्लिङि अस्य एत्वं भवति। घूमा स्था गा पा जहाति साम। तत्र पा ग्रहणेन अस्य ग्रहणं भवति। अयं प्रतिपदोक्तः वर्तते। अस्य एत्वं भवति आर्धातुके कितिलिङि आशीर्लिङि। एत्वे कृते रूपं भवति पेयात् पेयास्तां पेयासुः पेयाः पेयास्तं पेयास्ता पेयासं पेयास्म पेयास्म। एवमेव लुङि गातिस्था घूपा भूभ्यः परस्मैपदेषु। तत्र उक्तमेव सूत्रे गापा विह इणादेश पिबति गृह्येते। गा शब्देन इणः धातोः स्थाने जातः यः गा आदेशः स गृह्यते। इणो गा लुङि इति। तस्मात् परस्य सिचः लुग् भवति। इण धातोः लुङि अगात् इति रूपं भवति। पा शब्देन च कः पा शब्दः गृह्यते कः पा धातुः गृह्यते यस्य स्थाने पिबादेशो भवति शिति प्रत्यये परतः। सः कः अस्ति पापाने अस्यैव भवति सिचो लुक्। सिचो लुकि कृते लुङि रूपाणि भवन्ति अपात् अपाताम् अपुः अपाः अपातम् अपात अपाम् अपाव अपाम अपाम सोमम् अमृता अभूम। देवाः कथयन्ति वयं सोमपानेन अमृताः संजाताः स्मः। अपाम पा धातोः लुङि लकारे उत्तम पुरुष बहुवचने प्रयोगः। लृङि अपास्यत् अपास्यताम् अपास्यन् अपास्यः अपास्यतम् अपास्यत अपास्यम् अपास्याव अपास्याम। अग्रे अस्ति घ्रा गन्धोपादाने गन्धग्रहणे। अस्यापि धातोः स्थाने शिति प्रत्यये परतः जिघ्रादेशो भवति। पा घ्रा धमा सूत्रे अग्रे पिब जिघ्रा। यथा पा स्थाने पिबादेशः तथैव घ्रा स्थाने जिघ्रादेशः चतुर्षु लकारेषु।
अतः लटि जिघ्रति जिघ्रतः जिघ्रन्ति जिघ्रसि जिघ्रतः जिघ्रतः जिघ्रामि जिघ्रावः जिघ्रामः लिटि जग्रौ जघ्रौ जघ्रतुः जघ्रुः जघ्रिथ जघ्राथ जघ्रतुः जघ्र जघ्रौ जघ्रिव जघ्रिम लुटि घ्राता लृटि घ्रास्यति लोटि जिघ्रतु जिघ्रतात् लङि अजिघ्रत विधिलिंगी जिघ्रेत आशीर्लिंगी रूपद्वयम् घ्रायात् क्रिया संयोगादित्वात् वान्यस्य संयोगादेः इति विकल्पेन एत्वे एतो पक्षे घ्रेयात् एत्वा भाव पक्षे घ्रायात् लुङि विभाषा घ्राधेट् शाच्छासः इति सूत्रे घ्राधातोर् ग्रहणं वर्तते अतः घ्राधातोः परस्य सिचो लुक् विकल्पेन भवति लुक् पक्षे अघ्रात् अघ्राताम् अघ्रुः अघ्राः अघ्रातम् अघ्रात अघ्राम अघ्राव अघ्राम लुगभाव पक्षे यम अरम नमातां सक्च इति धातोः सगागमे सिचः इडागमे अग्रासीत् अग्रासिष्टाम् अग्रासिषुः अग्रासीः अग्राशिष्टम् अग्राशिष्ट अग्रासिषम् अग्रासिष्व अग्राशिष्म लिङि अग्रास्यत् एवं च अस्य धातोरूपाणि सम्पन्नानि भवतु पाठविरामः। ओम शान्ति शान्ति शान्तिः।